मुदाकरात्तमोदकं सदा विमुक्तिसाधकं स्खलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते बदैत्यगं नदासुभासुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं न वोदिदार्कभास्वरं नमः शूरारिनिर्जरं न दाधिकापदुर्धरं सुरेश्वरो निधीश्वरो गजेश्वरो गणेश्वरो महेश्वरो तमाश्रये परात्परो निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्चरं दरेदरोदरौ वरौ वरे भवत्रमक्षरौ कृपाकरौ क्षमाकरौ मुदाकरौ यशस्करौ मनस्करौ नमस्कृतां नमस्करोमि भास्वरं न किञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्तनौ सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तितन्दकान्तिमन्तकान्तिकात्मजो अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनौ हृदन्तरे निरन्तरौ वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेन्न योऽन्वः प्रजल्पति प्रभादके हृदि स्मरन् गणेश्वरम् अरोगदामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमप्युपैति चोचिरात्।